वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि। लघुशब्देन्दुशेखर ग्रन्थस्य कारक प्रकरणं समाश्रित्य चर्चा करिष्यते। अद्य आलोच्य सूत्रं भवति अकथितं च। अधुना पाठस्य मुख्यांशाः उपस्थाप्यन्ते। सूत्रार्थः, प्राचां मतं तत् खण्डनं च, भाष्यकारस्य मतं, प्रधान अप्रधान कर्म निरूपणं, द्विकर्मक धातूनां कर्मणि लकार व्यवस्था। आदौ उपक्रमः, अपादान करण अधिकरण कर्मकर्ता इत्यादि क्रमेण षट्कारकाणि स्वीकृतानि पाणिनिना। एतदर्थं नियमाः अपि प्रणीताः, परन्तु बहुषु स्थलेषु एतेषां व्यतिक्रमो दृश्यते। प्रोक्तनियमान् विहाय वक्तुः इच्छया कारकाणां प्रयोगः दृष्टिगोचरी भवति। अतः विवख्यातः कारकाणि भवन्ति इति प्रवादो अस्ति। कर्मादिषु निश्चयो नास्ति तदुक्तं भर्तृहरिणा। वस्तुतः तद् अनिर्देश्यं न हि वस्तु व्यवस्थितं, स्थल्येषा पच्यते ह्येषा विवख्या दृश्यते यतः इति उक्तम्। अनेन विवख्यातः कारकाणि भवन्ति इति आयाति, अर्थात् स्थाली पचति, स्थाल्या पचति, स्थाल्यां पचति इति एवं आदयः प्रयोगाः भवन्ति। अतः कारकाणि सर्वदा विवख्याधीनानि सन्ति। विवख्याम् आश्रित्य पाणिनिना अपि सूत्राणि प्रणीतानि। यथा अकथितं च इति सूत्रं। यदा अपादानत्वादिना विवख्या तदा तु पंचम्यादि एव। यदा तेन रूपेण अविवख्या किन्तु कर्मत्वेन विवख्या तदा अकथितं च इति सूत्रेण कर्मसंज्ञा विधीयते। एतदर्थं पाणिनिना सूत्राणि प्रणीतानि। अधुना सूत्रार्थः विविच्यते। इदं संज्ञासूत्रं, कर्मसंज्ञा विधायकम् इदं सूत्रम्। अकथितम् इति प्रथमान्तं पदं, च इति अव्ययपदं, द्विपदात्मकं सूत्रमिदं। कर्तुरीप्सिततमं कर्म इति सूत्रात् कर्मपदम् अनुवर्तते। कारकेत्यस्य अधिकारोऽपि वर्तते। अतएव अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यातिति सूत्रार्थः प्रतिपादितः सिद्धान्तकौमुद्यां लिखितेन। अत्र अकथित शब्दो असंकीर्तितपरः अविवक्षितार्थः। अत्र अप्रधानार्थकः अकथित शब्दो न गृह्यते। अत्र सूत्रे अप्रधानार्थक स्वीकारे गोः पयोदोग्धि गां पयोदोग्धि इति वाक्यस्य उपस्थितिः न स्यात्। अतएव अत्र अकथित शब्दः असंकीर्तितपरः अविवक्षितार्थः इति नागेशेन उक्तः। यतः गोः पयोदुग्धीत्यत्र उद्देश्याश्रयस्य पयसः प्राधान्यम् अस्ति। गोः अप्राधान्यम्। अविवक्षितार्थ स्वीकारे अपादानस्य विवक्षापूर्वकं कर्मत्वेन विवक्षायां कर्मसंज्ञास्थले गां पयोदोग्धीति रूपं भवति। अपादानत्व विवक्षायां गोः पयोदोग्धि इति एवं रूपेण
वाक्यादिस्य साधुत्वं भवति, अन्यथा गां पयो दुग्धि इत्येवम् एकं वाक्यं भविष्यति। वस्तुतः अविवक्षा द्विविधा भवति, यथा प्राप्तिपूर्विका अविवक्षा, अप्राप्तिपूर्विका अविवक्षा। प्रसक्तायाः अपादानत्वादिसंज्ञायाः अपादानत्वेन अविवक्षा भवति प्राप्तिपूर्विका अविवक्षा। यथा गांगदोग्धिपयः इति गोः इत्यत्र अपादान संज्ञा प्राप्ता, अपादानस्य अविवक्षायां कर्म संज्ञा विहिता। अप्रसक्तायाः अपादानत्वादिसंज्ञायाः अपादानत्वेन विवक्षा भवति अप्राप्तिपूर्विका अविवक्षा। सर्वथा अपादानत्व अप्राप्तिरूपा अविवक्षा भवति। यथा बलिं याचते वसुधाम्, अर्थात विषय प्रसक्ति पूर्वक अविवक्षायां सर्वथा पूर्व विधेः अप्रसक्तौ च अकथितां च सूत्रस्य प्रवृत्तिर्भवति इति नागेशेन उक्तम्। उभयत्र कारकत्व व्याप्य अपादानादीनां कर्मत्वेन बोध भवति। अतः गां पयो दुग्धि इत्यत्र गोकर्मक पयःकर्मक दोहनानुकूल व्यापारः इति शब्दबोध भविष्यति। अत्र विषये प्राचीन वैयाकरणानां मतं विविच्यते। अधुना प्राचीन वैयाकरणानां मते अकथितं च इति सूत्रेण कर्म संज्ञायां द्वितीया विभक्तौ संबंधत्वेन शब्दबोधो भवति। यतः अकथितं च इति सूत्रेण अपादानादिकारकाणाम् अविवक्षायां कर्म संज्ञा विधीयते। अतः तत्र संबंध सामान्ये शेषे षष्ठी इति सूत्रेण षष्ठी प्राप्नोति। अत्र प्राप्त षष्ठीं प्रबाध्य कर्म संज्ञा भवति। अतः कर्मणः संबंधत्वेन बोध भवति इति प्राचीनानां मतम्। अत्र प्राचीन मतखण्डनम् उपस्थाप्यते। अपादानादि संज्ञा विधायक सूत्राणाम् अभावे सर्वत्र षष्ठी विभक्तिः प्राप्नोति इति स्वीकारे कर्मादिकारकाणां संबंधत्वेन बोधः स्यात्। परन्तु कर्मादिकारकाणां न कुत्रापि संबंधत्वेन बोध दृश्यते। अतः अविवक्षास्थले अकथितं च सूत्रेण विधीयमानायाः कर्म संज्ञायाः द्वितीया विभक्तिः भवति। एवं च तस्याः द्वितीयायाः कर्मत्वेन बोधः स्वीक्रियते न तु संबंधत्वेन। कर्तुरीप्सिततमं कर्म इति सूत्रेण विधीयमानायाः कर्म संज्ञायाः द्वितीया भवति। तस्याः अपि द्वितीयायाः कर्मत्वेन बोध भवति। अतः कर्मणि द्वितीया इति सूत्रेण विहितायाः द्वितीयायाः वैरूप्यं न स्यात्। कर्मत्व पुरस्कारेण कर्मवाचकता विधायकत्वे संबंध पुरस्कारेण कर्मवाचकता विधायकत्वे च स्वीकारे कर्मणि द्वितीया इत्यस्य वाक्यभेदः स्यात्। एकवाक्येन वैरूप्येण च बोधः भवितुं नार्हति। अतः संबंधत्वेन बोधः न भवति। इत्थं प्राचीन वैयाकरणानां मतं खण्डितं नागेशेन। अत्र भाष्यमतं विविच्यते। कर्तुरीप्सिततमं कर्म तथा युक्तं चानिप्सितम् इति सूत्रद्वयं न करणीयम्। यतः सूत्रद्वय विषयेपि फलाश्रयत्व
कार्यत्व विवक्षायाम अकथितं च सूत्रेण कार्य सिद्धि स्यात् इति आशंक्य द्वयोः सूत्रयोः अभावे वारणार्थानाम् ईप्सितः सूत्रम् अपवादः स्यात्। एवं च अग्नेर्माणवकं वारयति इति वाक्ये माणवकस्यापि अपादान संज्ञा स्यात् इति भाष्ये समाहितम्। भाष्यकारस्य अयमेव आशय भवति कर्म संज्ञा विधायकं यत् सूत्रद्वयम् अस्ति कर्तुरीप्सिततमं कर्म तथा युक्तं चानेप्सितम् इति सूत्रद्वयं न करणीयम् एवं च अकथितं च इति सूत्रेण लक्ष्य सिद्धि भवति भाष्यकारस्य एतादृशी शंका। समाधानं भाष्यकारस्य किं यदि सूत्रद्वयं न क्रियेत तर्हि अग्नेः माणवकं वारयति इति वाक्ये माणवकस्यापि अपादान संज्ञा स्यात् इति समाहितम्। अकथितं च इति सूत्रेण विहितायाः कर्मसंज्ञायाः द्वितीया विभक्तेः संबंधत्वेन बोधस्वीकारे भाष्यस्य आशंका अनुत्थिता स्यात्। दुहादीनां व्यापारद्वयार्थकत्वे गवादीनाम् अपि फलाश्रयत्वात् कर्तुरीप्सिततमं कर्म इत्यनेन एव कर्मत्वे सिद्धे अकथितं च इति सूत्रं प्रत्याख्यातं भाष्यकृता। अर्थात विभागानुकूल व्यापारार्थकः दुधातुः। अत्र विभागः पयोनिष्ठः, तदनुकूल व्यापारः गोनिष्ठः, तदनुकूलो व्यापारः गोपनिष्ठः। नटस्य गाथां शृणोति इति वाक्ये नटस्य कर्म संज्ञा प्राप्नोति इति शंका। अप्राप्ति पूर्विका अविवक्षा पक्षे प्राप्तां षष्ठीं बाधित्वा कर्म संज्ञा विधीयते। अतः नटस्य गाथां शृणोति इति वाक्य घटकस्य नटस्य कर्म संज्ञा स्यात् इति शंका आगच्छति। यतः नटस्य सर्वथा अपादानादेः अप्राप्तिः एव अस्ति। अत्र समाधानं क्रियते। अप्राप्ति पूर्विका अविवक्षा इति पक्षे कारकस्य एव कर्म संज्ञा भवति, न तु संबंधस्य कर्म संज्ञा। नटस्य गाथां शृणोति इत्यत्र नटः नकारकम्, अतः अकथितं च इति सूत्रेण नटस्य कर्म संज्ञा न भवति। क्रियाजनकं कारकम् इति अस्माभिः उच्यते, नागेशेनापि सिद्धान्तितम्। अत्र गाथा द्वारा श्रवण क्रियायाः जनकत्वात् नटस्य कारकत्वं समागतम्। अतः नटस्य कर्म संज्ञा स्यात् इति पुनरपि शंका आयाति। वस्तुतः यद्यपि नटस्य कारकत्वं सिद्धं तथापि नटस्य कर्मणा साकम् अन्वयो न भवति। यतः नटस्य गाथां शृणोति इति वाक्यस्य नट निश्सरन्तीं गाथां शृणोति इत्यर्थः। नटस्य निस्सरण क्रियायाम् अन्वयो भवति न तु कर्मणा साकम्। अकथितं च इति सूत्रेण कर्मयुक् कारकस्य कर्म संज्ञा भवति। अतएव नटस्य कर्म संज्ञा अकथितं च इति सूत्रेण न भवति। दुह्यादेः परिगणन अनन्तरं कर्मयुक् भवति। नटस्य गाथां शृणोति इत्यत्र दुह्यादि धातूनां योगाभावात् कर्म संज्ञा न भवति। नटस्य कर्म संज्ञा स्यात् इति पुनरपि शंका उत्थाप्यते। नटस्य गाथां शृणोति इति वाक्ये नट निश्रुत गाथा श्रवणात् आख्यातपयोगे इति सूत्रेण
नटस्य अपादान संज्ञा प्राप्नोति। अतः अपादानस्य अविवक्षायां प्राप्तिपूर्विका अविवक्षा भवति। अतः नटस्य अकथितं च सूत्रेण कर्म संज्ञा स्यातीति पुनरपि शंका आगच्छति। अत्र समाधानं क्रियते। नियमपूर्वक विद्यास्वीकारे एव आख्यातोपयोगे इति सूत्रेण अपादान संज्ञा विधीयते। अत्र नियमपूर्वक विद्याग्रहणाभावात् आख्यातोपयोगे इति सूत्रेण अपादान संज्ञा न भवति। अतः नटस्य कर्म संज्ञा न स्यात्। यदि नटस्य अपादान संज्ञा न भवति तर्हि नटात् निस्सरन्तीं गाथां शृणोति इत्यत्र नटशब्दात् कथं पंचमी इति प्रश्नः समुदेति। वस्तुतः निस्सरण क्रियां प्रति नटस्य अपादानत्वम् अस्ति, न तु श्रवण क्रियां प्रति अपादानत्वम्। अतः नटशब्दात् पंचमी सिद्धा। नटस्य गाथां शृणोति इति वाक्य घटकस्य नटस्य दुहादि परिगणना बलेन कर्म संज्ञा न भवति। अकथितं च सूत्रस्य प्रवृतौ धातूनां परिगणनं कृतं सिद्धान्तकौमुद्यां दीक्षितेन। अधुना तेषां विषये चर्चा करिष्यते। दुहु याच पच दंड रुधि प्रच्छि ची ब्रूषाशु जी मथमुषाम कर्मजुक् स्यात् कथितं च तथा स्यात् निह्रू कृष्ववहाम। दुहादीनां द्वादशानां तथा निप्रभृतीनां चतुर्णां कर्मणा यत् उज्यते तदेव कथितं कर्म इति परिगणनं कृतं। दुहादि षोडश धातुवाच्य व्यापारजन्य फलाश्रय प्रधान कर्म संबद्ध अकथित कारकस्य ब्रूसास धातु द्वयातिरिक्ते धात्वर्थ व्यापारात् प्रागेव कर्मणः संबद्धत्वम्। यथा गोः सकाशात् पयोदोग्धि इत्यत्र दुहु धात्वर्थ दोहन व्यापारात् प्रागपि गवासाकं पयस संबंधः आसीत्। दोहन व्यापारस्य अनन्तरम् अपि ब्रूसास विषये तु अपादानादिकारकाणां धात्वर्थ व्यापारानन्तरं कर्मणा साकं योग भवति। माणवकं धर्मं ब्रूते इत्यत्र कथनान्तरं भाषण क्रियया साकं संप्रदानस्य अन्वयो भवति। सति संभवे प्राक् तत्संबद्धत्वम् एव ग्राह्यम्। अविनीतं विनयं याचते इत्यत्र असंभवात् अनन्तरम् इति बोध्यम्। उभयथा कर्मयोगस्थले गाम्पयोदोग्धि स्थल्यामित्यादौ स्थल्यादेः अधिकरणत्व विवक्षायामपि अकथितं च सूत्रेण कर्म संज्ञा न भवति। एवं च अपादानादि शब्देन अपादान संप्रदानाधिकरणानि एव गृह्यन्ते, करणं तु न गृह्यते। हस्तं गां पयोदोग्धिः इति वाक्यं न स्यात्। वस्तुतः हस्तकरणस्य दुहुधात्वर्थ व्यापार अनन्तरम् अपि पयसा कर्मणा साकम् अन्वयो न भूत्वा गोस्तनेन अथवा दोहन क्रियया साकम् अन्वयो भवति। अधुना प्रधान अप्रधान कर्म निरूप्यते।
गामदोग्धिपयः इत्यत्र अपादानत्वेन गोशब्दात् पंचमी प्राप्ता, किंतु अपादानत्वेन अविवक्षायां कर्मत्वेन विवक्षया अकथितं च इति सूत्रेण कर्म संज्ञा विधीयते। अत्र पयः इति प्रधान कर्म, तस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्म संज्ञा भवति। अत्र प्रधान अप्रधान कर्म गौः इति। एवंच दुहादीनाम् एक व्यापारार्थ स्वीकृत पक्षे गामिति गौण कर्म तथा च कर्मणि प्रत्यये गौण कर्मणि प्रत्ययत्वात् गौः दुह्यते पयः इति रूपं निष्पन्नम्। पूर्वोक्त षोडश धातूनां द्विकर्मकत्वम् अकथितं च इति सूत्र विहित कर्मणोः गौणत्वं पयः संबंधी गोकर्मकं दोहनम् इत्यर्थः। द्विकर्मक धातूनां कस्मिन् कर्मणि प्रत्ययः इति मनसि जिज्ञासा उदेति। अस्मिन् विषये उच्यते गौणे कर्मणि दुह्यादेः प्रधाने निहृकृष्ववहां बुद्धिभक्ष्यार्थयोः शब्दकर्मणां च निजेच्छया प्रयोज्य कर्मणि अन्येषां ण्यन्तानां लादयो मता इति नियमो वर्तते। कर्मवाच्ये दुहादीनां द्वादश धातूनां गौणे कर्मणि लकारो विधीयते। निहृकृष्ववहामिति चतुर्णां धातूनां प्रधाने कर्मणि लकारो भवति, अर्थात गौणे कर्मणि प्रथमा, प्रधाने कर्मणि द्वितीया, दुह्यादि धातूनां योगे। अन्येषां चतुर्णां धातूनां योगे प्रधान कर्मणि प्रथमा, गौणे कर्मणि द्वितीया स्यात्। एवं नियमः आचार्यैः कृतः। अत्र विषये नागेशमतम् उपस्थाप्यते। दुह्यादि षोडश धातूनां व्यापार द्वयार्थकत्वं स्वीकृत्य अकथितं च इति सूत्रं न करणीयम् इति नव्याः नागेशादयः स्वीकुर्वन्ति। गामदोग्धिपयः इत्यत्र गौः पयः त्यजति, गवा पयः त्याजयति इत्यर्थ प्रतीत्य दुधातोः द्रव द्रव्य विभागानुकूल व्यापारानुकूल व्यापारो अर्थः स्वीकृतः नव्यैः वैयाकरणैः। एवंच नव्यानां मते गवादीनाम् एव प्रधान कर्मत्वं तत्रैव कर्मणि लकारो विधीयते। प्रधान कर्मत्वं च कर्तृप्रत्यय समविव्याहारे कर्तृनिष्ठ प्रधान व्यापार विशेषण फलाश्रयत्वम् इति। अत्र गोपनिष्ठ धूधात्वर्थ प्रधानी भूत व्यापारे विभागानुकूल व्यापार रूप फलस्य साक्षात् अन्वयो भवति। एतत् फलं गोनिष्ठम्, अतएव गो भवति प्रधान कर्म। इत्थं व्यापार द्वयार्थ स्वीकारेपि कर्मणि प्रत्यये गौः पयो दुह्यते इति प्रयोगः उपपद्यते। अत्र प्राच्यनव्ययोः मतभेदो दृश्यते। प्राचीनानां मते एकः व्यापार, नव्यानां मते व्यापार द्वयम्, इयनेव भेदः। गर्गाः शतं दण्ड्यन्ताम् इत्यत्र शतं प्रधानकर्मे इति शङ्का। गर्गेभ्यः
शतं दण्डयति राजा इति वाक्ये गर्गस्य संप्रदानत्वेन अविवक्षायाम् अकथितं च इति सूत्रेण कर्मसंज्ञायां गर्गान् शतं दण्डयति इति वाक्ये गर्गान् अप्रधान कर्म शतं भवति प्रधान कर्म। अतः शतम् इत्यस्य प्रधान कर्मत्वात् गर्गान् इति कर्मणः आवृत्तिः न भवति। एवं च प्रत्येक गर्गेण शतात्मिका मुद्रा दंडरूपेण देया इति भाष्योक्तिः असंगता स्यातिति शंका आयाति। अत्र समाधानं क्रियते। प्राधान्यं द्विविधं भवति, यथा आर्थ प्राधान्यं शाब्द प्राधान्यं। पुत्रेण सहागतः पिता इति वाक्ये आगमन क्रियायां पितुः अन्वयात् पितुः प्राधान्यम् अस्ति। एतत्तु शाब्दं प्राधान्यं, पुत्रस्य अप्राधान्यं वर्तते। परन्तु पुत्रं विना पिता आगमने असमर्थः। अतः पुत्रस्य आर्थिकं प्राधान्यं वर्तते। इत्थं शाब्दिकं प्राधान्यं गर्गकर्मनिष्ठम्, उद्देश्यत्वरूपम् अर्थप्राधान्यं शतकर्मनिष्ठम्। तथा च भाष्ये उक्तम् अर्थिनश्च राजानो हिरण्येन भवन्ति न प्रत्येकं दण्डयति। अतः उद्देश्यत्व रूप आर्थिक प्राधान्य पक्षे भाष्योक्ति ही संगच्छते। एवं च कर्मणि प्रत्यय अर्थात कर्मवाच्ये गर्गाः शतं दण्ड्यन्तामित्यत्र गर्गाणां प्राधान्यात् गर्गकर्मणः उक्तत्वात् प्रथमा सिद्धा। गर्गाः इति बहुवचने वर्तते, अतएव दण्ड्यन्ताम् इत्यत्रापि बहुवचनं स्यात्। सकारमसि चोदितः इति वाक्यस्य साधुत्व प्रदर्शनम्। मत्वः त्वं सकारं चोदयसि इति वाक्ये मत्तः इत्यस्य अपादानत्वेन अविवक्षायां कारकत्वेन च विवक्षायाम् अकथितं च इति सूत्रेण कर्मसंज्ञायां मां त्वं सकारं चोदयसि इति वाक्यं संपन्नम्। अत्र जिज्ञासायां पणं नियन्तस्य चोदयते अर्थः। जिज्ञासायां ज्ञापनं नियन्तस्य चोदयते अर्थः। व्यापारद्वयार्थक पक्षे ज्ञानानुकूल व्यापारानुकूल व्यापार अर्थः चोदयते, चोदित धातुः। एक व्यापारार्थक पक्षे सकारं भवति प्रधान कर्म, व्यापारद्वयार्थक पक्षे मां सकारं च उभयं भवति प्रधान कर्म। परन्तु शाब्दं प्राधान्यं जुष्मद् अर्थनिष्ठम्। अतः कर्मणि प्रत्यये प्रधान कर्मणः उक्तत्वात् सकारमसि चोदितः इति प्रयोगः उपपद्यते। चोदितः इत्यत्र कर्मणि अक्त प्रत्ययः। द्विकर्म धातूनां कर्मणि लकारः व्यवस्थाप्यते। एक व्यापारार्थकत्वे गवादीनाम् अकथितं च सूत्रेण कर्म संज्ञा भवति। एवं च आदिकर्म भिन्नत्वात् अप्राधान्यात् एव अर्थात गौणे कर्मणि लकार व्यवस्था क्रियते।
व्यापार द्वयार्थकत्वेतु प्रधान कर्मणि लकार व्यवस्था। अतएव उक्तम प्रधान कर्मणि आख्येये लादीनाम आहूद विकर्मणाम अप्रधाने दुहादीनाम ण्यन्ते कर्तृश्च कर्मणः इति भर्तृहरिकारिका वर्तते। गाम दुग्धिपयः इत्यत्र पंचमी द्वितीया षष्ठीनाम व्यवस्था। अत्र गाम दुग्धिपयः इति वाक्ये पंचमी प्राप्ता, द्वितीया अपि प्राप्ता, षष्ठी अपि प्राप्ता। तत्र कीदृशी व्यवस्था स्यात् इति जिज्ञासायाम् उच्यते। यदि अपादानत्वेन गवादेः विवक्षा तदा पंचमी एव, यथा गोः पयो दोग्धि। यदा कर्मत्वेन विवक्षा तदा द्वितीयैव, यथा गां पयो दोग्धि। यदा क्षीरान्वयी संबंध प्रतियोगित्वेन विवक्षा तदा षष्ठी एव। द्विकर्मसु गवादीनां कर्मत्व अविवक्षया क्रियान्वये षष्ठी विभक्ति ही न भवति अनविधानात् प्रयोगाभावात् इति। अर्थात सर्वत्र षष्ट्यन्तार्थस्य क्रियान्वय विवक्षायां षष्ठी अभावः इति तु नियमो नास्ति। क्वचिदेव इति मनसि निधाय नागेश समाधत्ते यत् स्व अन्वय योग्य नामार्थ अन्वये संभवति षष्ट्यर्थस्य क्रियान्वयो अव्युत्पन्नः इति वचनानुसारेण क्रियायां संबंधत्वेन विवक्षायां षष्ठी न भवति। तेन मातुः स्मरति इत्यादौ षष्ठी प्रयोगे न दोषः। षष्ट्यंत पद उपस्थाप्यस्य क्रियया द्रव्येण च उभयत्र अन्वय संभावनायां द्रव्ये एव अन्वयो भवति न तु क्रियायां। षष्ट्यंत पद उपस्थाप्यार्थस्य स्वसमविव्याहृत स्वानय योग्य द्रव्ये अन्वयो भवति। अतः तण्डुलानाम् ओदनं पचति इत्यत्र तण्डुलानाम् इति षष्ट्यंत पद उपस्थाप्य अर्थः विक्लित्याश्रये ओदने अन्मेति न तु पाक क्रियायाम्। अतएव कर्तुरीप्सिततमं कर्म इति सूत्रे भाष्ये द्व्यर्थश्चैव पचिः विकार योगे षष्ठी इति उक्तम्। अर्थात विक्लितिः विक्लिति अनुकूल व्यापारश्च पच धात्वर्थः। तण्डुलानाम् ओदनं पचति इत्यत्र विक्लित्याश्रये अन्वयात् षष्ठी भवति। सूत्रस्य उदाहरणं प्रस्तूयते। द्विकर्मकाणां षोडशधातूनां योगे अपादानादिकारकाणाम् अविवक्षायां कर्मसंज्ञा भवति। षोडशधातूनां कृते षोडश उदाहरणानि प्रदर्शितानि सिद्धान्तकौमुद्याम्। अधुना उच्यते दुधातोः उदाहरणं गां दोग्धि पयः। तस्य अपादानादि विवक्षायां गौः पयः दोग्धिः इति आसीत्। कर्मवाच्ये किं रूपं? गौः दुह्यते पयः इति। याच धातुः उदाहरणं भवति बलिं याचते वसुधाम्। अत्र द्वितीय कर्मसंज्ञायाः पूर्वं वाक्यम् आसीत् बलेः वसुधां याचते इति। तत्र कर्मवाच्ये बलिः वसुधां याच्यते इति। पच धातुः उदाहरणं भवति तण्डुलान्
ओदनं पचति। तत्र पूर्वं किम् आसीत्? न तण्डुलैः ओदनं पचति। अत्र करणस्य अविवक्षायां तण्डुलान् ओदनं पचति इति। कर्मवाच्ये तण्डुलाः पच्यन्ते ओदनम् इति। दण्डधातुः उदाहरणं शतं गर्गान् दण्डयति। इतः पूर्वं कर्मणः अविवक्षायाः पूर्वं गर्गेभ्यः शतं दण्डयति इति वाक्यम् आसीत्। कर्मवाच्ये गर्गाः शतं दण्ड्यन्ते इति रूपम्। रुद्धातुः उदाहरणं व्रजम् अवरुणद्धि गाम् इति। इतः पूर्वं वाक्यस्य स्वरूपम् आसीत् व्रजे अवरुणद्धि गाम्, अर्थात् अत्र अधिकरणकारकस्य व्रजे इत्यस्य अविवक्षायां कर्मसंज्ञायां व्रजम् अवरुणद्धि गाम् इति जातम्। कर्मवाच्ये व्रजो अवरुध्यते गाम् इति। प्रचधातुः उदाहरणं भवति माणवकं पन्थानं पृच्छति। इतः पूर्वं किम् आसीत्? माणवकात् पन्थानं पृच्छति। अत्र माणवकात् इति अपदानकारकम्। अपदानकारकस्य अविवक्षायाम् अकथितं च सूत्रेण कर्मसंज्ञा, अतएव माणवकं पन्थानं पृच्छति। तत्र कर्मवाच्ये माणवकः पन्थानं पृच्छते इति। चिधातुः उदाहरणं भवति वृक्षम् अवचिनोति फलानि। इतः पूर्वम् आसीत् वृक्षात् अवचिनोति फलान्। वृक्षात् इत्यत्र अपदानकारकम् आसीत्। अपदानकारकस्य अविवक्षायां कर्मत्वेन विवक्षायां वृक्षम् अवचिनोति फलानि इति। तत्र कर्मवाच्ये वृक्षो अवचीयते फलानि इति। ब्रूधातुः उदाहरणं भवति माणवकं धर्मं ब्रूते। इतः पूर्वं वाक्यस्य स्वरूपं माणवकाय धर्मं ब्रूते इति। अत्र संप्रदानकारकस्य माणवकाय इत्यस्य अविवक्षायां कर्मसंज्ञायां माणवकं धर्मं ब्रूते इति जातम्। कर्मवाच्ये तु माणवकः धर्मम् उच्यते इति। सस्धातुः उदाहरणं माणवकं धर्मं सस्ति इति। पूर्वम् आसीत् माणवकाय धर्मं शास्ति। अत्रापि संप्रदानकारकस्य माणवकाय इत्यस्य अविवक्षायां कर्मसंज्ञायां माणवकं धर्मं शास्ति इति जातम्। अत्र कर्मवाच्ये माणवको धर्मं शिष्यते इति। जी धातुः उदाहरणं भवति शतं जयति देवदत्तम्। इतः पूर्वं वाक्यम् आसीत् शतं जयति देवदत्तात् इति। कर्मवाच्ये शतं जीयते देवदत्तः इति। मथ धातुः उदाहरणं सुधां क्षीरनिधिं मथनाति। इतः पूर्वं वाक्यम् आसीत् सुधा अयि क्षीरनिधिं मथनाति। अत्र सुधा इत्यत्र संप्रदानकारकस्य अविवक्षायां सुधां क्षीरनिधिं मथनाति इति। अत्र कर्मवाच्ये मथनाति सुधां क्षीरनिधिः मथ्यते इति कर्मवाच्ये रूपं भवति। मृष्धातुः उदाहरणं भवति देवदत्तं शतं मुष्णाति। इतः पूर्वम् आसीत् वाक्यं देवदत्तात् शतं मुष्णाति। देवदत्तात् इत्यत्र
अपादान कारकस्य अविवक्षायां कर्म संज्ञायां देवदत्तम इति जातम। देवदत्तम सत्तम मुष्णाति इति। अत्र कर्मवाच्ये देवदत्तः शतं मुष्यते इति रूपम्। निधातुः उदाहरणं ग्रामम् अजां नयति। इतः पूर्वम् आसीत् ग्रामे अजां नयति। ग्रामे इत्यत्र अधिकरणकारकम् आसीत्। अस्य अधिकरणकारकस्य अविवक्षायां कर्मसंज्ञायां ग्रामम् अजां नयति इति। कर्मवाच्ये तु ग्रामम् अजा नीयते इति। हृधातुः उदाहरणं ग्रामम् अजां हरति। इतः पूर्वं वाक्यम् आसीत् ग्रामे अजां हरति। अत्रापि अधिकरणकारकस्य अविवक्षायां ग्रामम् इति कर्मसंज्ञा जातम्। कर्मवाच्ये ग्रामम् अजा ह्रियते इति। कृष्धातुः उदाहरणं ग्रामम् अजां कर्षति। इतः पूर्वम् आसीत् ग्रामे अजां कर्षति। अत्रापि ग्रामे इत्यत्र अधिकरणकारकस्य अविवक्षायां कर्मसंज्ञायां तु ग्रामम् अजां कर्षति इति। कर्मवाच्ये ग्रामम् अजा कृष्यते इति रूपम्। वह धातुः उदाहरणं ग्रामम् अजां वहति। इतः पूर्वं वाक्यम् आसीत् ग्रामे अजां वहति। अत्रापि अधिकरणकारकस्य अविवक्षायां कर्मसंज्ञायां ग्रामम् इति जातम्। कर्मवाच्ये ग्रामम् अजा उह्यते इति। इत्थम् अकथितं च इति सूत्रं व्याख्यातम्। अधुना पाठ्यांशसारः उपस्थाप्यते। अकथितं च इति कर्मसंज्ञा विधायकं सूत्रं। विवक्षातः कारकानि भवन्ति। सूत्रे अकथितपदम् असंकीर्तितपरम् अविवक्षितम् इत्यर्थः। यदा अपादानादिकारकाणां विवक्षा न भवति तदा अनेन सूत्रेण कर्मसंज्ञा। अविवक्षा द्विधा भवति, प्राप्तिपूर्विका अप्राप्तिपूर्विका। प्राप्तां षष्ठीं प्रबाध्य कर्मसंज्ञा भवति अकथितं च सूत्रेण इति प्राचां मतम्। नागेशमते तु अपादानादिसंज्ञासूत्राभावेऽपि सम्बन्धत्वेन बोधं न भवति। अप्राप्तिपूर्विका विवक्षा इति पक्षेऽपि कारकस्य एव कर्मसंज्ञा। अतः नटस्य गाथां शृणोति इत्यत्र न कर्मसंज्ञा। दुहादीनां द्वादशानां निप्रभृतीनां चतुर्णां कर्मणा यद् युज्यते तदेव कथितं कर्म। कर्मवाच्ये दुहादीनां द्वादश धातूनां गौणे कर्मणि लकारो विधीयते। कर्मवाच्ये नि ह्रु कृष्व वहाम् इति चतुर्णां धातूनां प्रधाने कर्मणि लकारो भवति। नागेषु धातुः व्यापारद्वयार्थं स्वीकृत्य सर्वत्र प्रधाने कर्मणि लकारो भवति इति प्रतिपादयति। प्राधान्यं द्विविधं भवति, अर्थप्राधान्यं शब्दप्राधान्यं। दुहादिधातूनां व्यापारद्वयार्थकत्वं स्वीकृत्य अकथितं च सूत्रं प्रत्याख्यातम्।